ॐ वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। मन्त्रसत्यं पूजा सत्यं सत्यमेव निरञ्जनं गुरुर्वाक्यं सदा सत्यं सत्यमेव परं पदम्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः। पितृमातृसुहृद्बन्धु विद्यातीर्थानि देवता न तुल्यं गुरुनाम शीघ्रं स्पर्शमेव परं पदम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरुः पदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरुः कृपा। ब्रह्मानन्दं परं सुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम्। एकं नित्यं विमलमचलं सर्वाधिसाक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात्। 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 ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव वन्दनान् मृत्योर्मुक्षे मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षे मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीय मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीय मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीय मामृतात्। अस्मिन् परात्मन् ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातलयवास विष्णौ। अस्मिन् परात्मन् ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातलयवास विष्णौ। अस्मिन् परात्मन् ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातलयवास विष्णौ। यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरः स्वधाम्नाम् अन्याश्च हस्तचरण स्वरणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरः स्वधाम्नाम् अन्याश्च हस्तचरण स्वरणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरः स्वधाम्नाम् अन्याश्च हस्तचरण स्वरणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ विश्वं विष्णुवर्षट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः शर्वः शर्वः शिवः स्थाणुः भूर्तादि निधिर्व्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शंभुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठः स्थविरो ध्रुवः अग्र्याः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेतः प्रजाभवः अह संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकप्रेमेयात्मा सर्वयोगविनिःसृतः वर्षोर्सुम्नः सत्यः समात्मा समितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा वप्रुर्विश्वयोनिः शुचिश्रवः अमृतः शाश्वतः स्थाणुः वरारोहो महातपः सर्वगः सर्वविद्वानु वृक्षसेनो जनार्दनः वेदो वेदविदयङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृतार्थकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दृष्टश्चतुर्भुजः। भ्राजिष्णुः भोजनं भोक्ता सहिष्णुर्जर्गदादिजः। अनधो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशुर्मोघः शुचिरूर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेदो वेदः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्योर्महाशक्तिर्महार्धुतिः। अनिर्देशवपुः श्रीमान् मे आत्मा महात्रिधृक्। महेश्वासो महिर्भर्ता श्रीनिवासः सतां गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दां पतिः। मरीचिधर्मनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिरः। गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः। निमिषो अनिमिषः शृङ्गी वाचस्पतिरुदारदिः। अग्रणी ग्रामणिः श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्रुतात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निर्वृत्तात्मा संवृतः संपरिमर्दनः। अहं संवर्तको बहिर्निर्लोधरणिधरः। सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग्विभुः। सत्कर्ता सत्कृतः साधुर्जुर्नारायणो नरः। असंख्येयो अप्रमेयात्मा विशिष्टः शिष्टकृच्छिः। सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः। वृषाहि वृषभो विष्णुन् वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः। ओजस्ते ज्योतिधुतिधरः प्रकाशात्मा प्रतापनः। ऋद्धः स्पष्टक्षरो मन्त्रचन्द्रांशुर्भास्करधुतिः। अमृतांशो शुद्भवो भानुः शशबिन्दुः सुरेश्वरः। औषधं जगतः सेतुः सत्यः धर्मपराक्रमः। भूतभव्यभवन्नाथः पवनः पावनो अनलः। कामः कामकृत् कान्तः कामः कामप्रदः प्रभुः। युगाधिकृत युगावर्तो नेकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित्। इष्टो अविशिष्टः शिष्टिष्टः शिखण्डी नहुषो वृषः। क्रोधः क्रोधकृतकर्ता विश्वबाहुर्महिर्धरः। अच्युतः प्रतीरथः प्राणः प्राणदो वासुवानुजः। अपां निधिर्धिष्ठानं प्रमत्तः प्रतिष्ठितः। स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानु रादिदेवः पुरन्दरः। अशोकस्तारणस्तारः शूरः शौर्यनीश्वरः। अनुकूलः शतावर्तः पद्मी पद्मनिभीक्षणः। पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत्। महिर्धिर्धो वृद्धितात्मा महाक्षोकर्णोत्थजः। अतुलः शर्भो भीमः समयज्ञो हर्विरिहरिः। सर्वलक्षण्यलक्षण्यो लक्ष्मीवान् सिमितञ्जयः। वीक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः। महीधरो महाभागो वेगवान् मिताशनः। उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुह्यः। व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः। परिर्धिः परमस्पस्तुष्टः पुष्टः शुभेक्षणः। रामो विरामो विरजो मार्गो नय्यो नयो ननः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः। ऋतुः सुदर्शनः कालः परमेष्ठिः परिग्रह। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम्। अर्थो अनर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णः स्थविष्ठो अभूर्धमयूपो महामखः। नक्षत्रनेमी नक्षत्रे क्षमः शामः समीहनः। यज्ञयज्ञो महेजश्च कृत्रुहं सत्रं सतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः। सुवर्तः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्। मनोहरो जित्क्रोधो वीरबाहुर्विदारणः। स्वाप्नः स्वावशो व्यापी नेकात्मनेककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मगुप्तकुद्धर्मी सदसच्छरं क्षरम्। अविज्ञातः सहस्रांशुः विर्धार्तः कृतिलक्षणः। गभस्तनेमिः स्थविस्तः सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवुषो देवभृद्गुरुः। उत्तरो गोप्तिर्गुप्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः। सोमुपो अमृतं तपः सोमः पुरजित्पुरुषोत्तमः। विनियोजयः सत्यः सत्यसन्धो दर्श्याः सत्वतां पतिः। जीवो विनियता साक्षी मुकुन्दो अमितविक्रमः। अम्भो निधिर्नातात्मा महोदधिशयो अन्तकः। अजो मर्याः स्वभाव्यो जितामित्रः प्रमोर्दनः। आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः। महर्षिः कपिलाचार्यः कृतज्ञो मैदिनीपतिः। त्रिपदा श्रीदशाध्यक्षो महाशृङ्गः कृतान्तकृत। महावराहो गोविन्दः सुषेणः कनकान्तकी। गुह्यो गभीरो गहनो गुप्तशक्रगदाधरः। वेदः स्वाङ्गो अजितः कृष्णो दृढः सङ्कर्षण्यो अच्युतः। वर्णो वारुणो वृक्षः पुष्कराक्षो महामनः। भगवान् भगवानन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्यः सहिष्णुर्गर्तृसत्तमः। सुधन्वा खण्डपरशुर्दारुणो द्रवणप्रदः। बृहस्पृक् सर्गदिव्यासो वाचस्पतिरयो निजः। त्रिसामा सामगः सामा निर्वाणं भेषजं भिषक्। सन्न्यासिकृच्छमः शान्तो निष्ठः शान्तिः परायणम। शुभाङ्गः शान्तिदः स्पृष्टः कुमुदः कुवलेशयः। गोहितो गोप्तिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिर्वर्ती निर्वृत्तात्मा संक्षेप्तां क्षेमकृच्छिवः। श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमताम्बरः। श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः। श्रीधरः श्रीकरः श्रेयः श्रीमालिकनियो आश्रयः। स्वक्षः शृङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्तिसंशयः। उदीर्णः सर्वतक्षुर्नीशः शाश्वस्थिरः। भूषयो भूषणो भूर्तिर्विशोकः शौकनाशनः। आर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो अपरीरथः प्रद्युम्नो अमितविक्रमः। कालनेमि निहावीरः शौरिः शूरजर्नेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः। कामदेवः कामपालः कामिकान्तः कृतागमः। अनिर्देशवपुर्विष्णो वीर अनन्तो धनञ्जयः। ब्राह्मण्यो ब्रह्मा कृत ब्रह्मा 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 विवर्धनः। ब्रह्माविद् ब्राह्मण्यो ब्राह्मी ब्राह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाकर्तुर्महायज्वा महायज्ञो महाहविः। स्तव्यः स्तव्यप्रियः स्तोतं स्तुतिः स्तोतः रणप्रियः। पूर्णः पूर्यता पुण्यः पुण्यकीर्तिरनामयः। मनोजवर्षतीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वर्षुर्सुमनाहविः। सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्यपरायणः। शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। भूतवासो वासुदेवः सर्वासु निलयो अनलः। दर्पः दर्पदो दृप्तो दुर्धरो अथर्पराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तिमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः। ऐकोनेकः समहकः किं यत् पदमनुत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वारसन्दादिगिति वीरः विषमः शून्यो धृताशिरश्चलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोधरक। सुमेधा मेधजो धन्यः सत्यमेधा धराधरः। तेजो वृषो धुतिधरः सर्वशस्त्रं भृतांवरः। प्रग्रहो निग्रहो व्यग्रो नेकशृङ्गो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्विदेकविदेकपात्। सामावर्तो अनिर्वित्तात्मा दुर्जयो दुरात्रिकमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः। शुभांगो लोकसारङ्गः स्तन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः। अर्को वासनः शृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागी सर्वेश्वरः। महाहृदो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो अनिलः। अमृतांशो अमृतं वपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजितृतुतापनः। नग्रो दोदुम्बरो अश्वश्चाणो रान्धुर्निषूदनः। सहस्रार्चिः सप्तजिह्वः सप्तेब्दः सप्तवाहनः। अमूर्ति अनधयो चिन्तयो भयकृत भयनाशनः। अणुभृत्कृशः स्थूलो गुणभृन् गुणो महान्। अधृतः स्वधृतः स्वास्यः प्रागवंशो वंशवर्धनः। भारभृतकथितो योगी योगीशः सर्वकामदः। आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः। धनुर्धनो धनुर्वेदो दण्डो दमयता दमः। अपराजितः सर्वसह्यो नियन्तो नियमो यमः। सत्त्ववानः सात्विकः सत्यः सत्यधर्मपरायणः। अभिप्रायः प्रियः रोहः प्रियकृतिप्रीतिवर्धनः। विहाय सगतिजोर्तिः सुरुचि हृद भृगविभोः। रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हृद्भुग्भोक्ता सुखदो नेकजो अग्रजः। अनिर्विण्णः सदामर्षि लोकाधिष्ठानं भूतः। सनातनतमः कपिलः कप्रिव्ययः। स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। अरुर्दः कुण्डली चक्री विक्रमायु अर्जिति शासनः। शब्दातिगः शब्दशः शिशिरः शर्वरीग्रह। क्रूरः पेशलो दक्षो दक्षिणः क्षमिणां वरः। विदोत्तमो वीतभयः पुण्यः स्वर्णकीर्तनः। उत्तराणो दुष्कृतिः पुण्योद्वः स्वपनाशनः। वीरः रक्षणः सन्तो जीवनः परिवर्तितः। अनन्तरूपो अनन्त श्री अर्जित मन्युभर्याप्रः। चतुरस्त्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिभूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः। जननो जन्म जन्मादि भीर्मो भीम पराक्रमः। अधार निलयो अधाता पुष्पहासः प्रजाग्रह। ऊर्ध्ववर्गः सत्पथाचारः प्राणदः प्रणवः प्रणः। प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः। भूर्भुवः स्वस्थ रुस्तारः सवितः प्रपितामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृद् यज्ञकृद् यज्ञि यज्ञभुक् यज्ञसाधनः। यज्ञान्तकृद् यज्ञगुहन्मन्मनाद एव च। आत्मयोनिः स्वयं जातो वैख्यानः सामगायनः। दैविकी नन्दनः स्पृष्टः क्षितिशः पापनाशनः। शङ्खवरन्दकी चक्री शारङ्गं दत्त्वा गदाधरः। रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। आत्मयोनिः स्वयं जातो वैख्यानः सामगायनः। दैवकी नन्दनः स्पृष्टः क्षितिशः पापनाशनः। शङ्खवरनन्दकी चक्री शारङ्गन्दाद्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। आत्मयोनिः स्वयं जातो वैख्यानः सामगायनः दैवकी नन्दनः स्पृष्टः क्षितिशः पापनाशनः। शङ्खवरनन्दकी चक्री शारङ्गन्दाद्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधः ॐ नमः इति। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। राम नाम वरानन ॐ नमः इति। ॐ आद्यलक्ष्म्यै नमः। ॐ विद्यालक्ष्म्यै नमः। ॐ सौभाग्यलक्ष्म्यै नमः। ॐ अमृतलक्ष्म्यै नमः। ॐ काललक्ष्म्यै नमः। ॐ सत्यलक्ष्म्यै नमः। ॐ भोगलक्ष्म्यै नमः। ॐ योगलक्ष्म्यै नमः। करचरणकृतं वा क्रियाजं कर्मजं वा स्वर्णं नयनजं वा मानसं वा अपराधं विहितं विहितं वा सर्वमेकक्षमस्व जय जय करुणाब्धे श्री महादेव शंभो। करचरणकृतं वा क्रियाजं कर्मजं वा स्वर्णं नयनजं वा मानसं वा अपराधं विहितं विहितं वा सर्वमेकक्षमस्व जय जय करुणाब्धे श्री महादेव शंभो। करचरणकृतं वा क्रियाजं कर्मजं वा स्वर्णं नयनजं वा मानसं वा अपराधं विहितं विहितं वा सर्वमेकक्षमस्व जय जय करुणाब्धे श्री महादेव शंभो। हर हर महादेव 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 शंभो। ॐ कृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ कृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। ॐ गणेश सूर्य आदित्य ॐ। ॐ गणेश सूर्य आदित्य ॐ। ॐ गणेश सूर्य आदित्य ॐ। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात्। यत्र योगेश्वरः कृष्णो यत्र पार्थोर्धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। यत्र योगेश्वरः कृष्णो यत्र पार्थोर्धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। यत्र योगेश्वरः कृष्णो यत्र पार्थोर्धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम।